ओम श्री सिद्धिबुद्धि सहित महागणाधिपतये नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते शुद्धजलाचमनीयं समर्पयामि। एक थाली में साकर वाळું पाणी બનાવેલું છે એમાંથી પાંજલની ચમચી કેટલી અડધી ચમચી ओम इक्षुरासाश्रमुत भूता शर्करा माला भारी कांदिया ओम भूर्भुवः सिद्धिबुद्धि सहित महागणाधिपतये नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते शुद्धजलाचमनीयं समर्पयामि। હવે જલની ચમચી ભરી એમાં ચંદન પધરાવવાનું, ચંદનનો છાંટો પધરાવી અને ગોળી નાખવાનું, પાણી ટૂંકમાં ચંદન વાળું બનાવી લેવાનું છે। ओम गंधर्वस्वा विश्वावसुः परिदधातु विस्मृतारिष्टये यजमानस्य परिधिरष्टग्निरीडितः मल्ल्या चालातां